सुन्दरकाण्डम् एकोनषष्टितमः सर्गः अनन्तरकार्यप्ररोचनम् एतदाज्ञागतत्सर्वं हनुमान् मारुतात्मजः भूय समुपचक्राम वचनं वक्तुमुत्तरं सबलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः शीलमाशाद्य सीताया मम च प्रवनं मनः आर्याया सदृशं शीलं सीताया प्लवकर्षभागा तपसा धारयेल्लोकान् कृतो वा निर्दहेतपि सर्वधादि प्रवृद्धोषो रावणो राक्षसाधिपः तस्य तां स्पृशतो गात्रं तपसा न विनाशितं न तदग्निशिखा कुर्या सम्पृष्टा बाणिना सती जनकात्मजा कुर्यात् यत्क्रोध कलुषीकृता जाम्बवत् प्रमुखान् सर्वान् अनुज्ञाप्य महाकरिन् अस्मिन्नेवङ्गते कार्ये भवतां च निवेदिते न्यायं स्म शकवैदेक्या दृष्टुं तौ भारतीवात्मजौ अगमे गोपिपर्याप्तक स राक्षसगणां पुरीं तां लङ्कां तरसा हन्तुं रावणं च महाबलं किं पुनः सकितो वीरैः बलवद्भिः कृतात्मभिः कृत्यास्त्रैर्प्रवकभिः शूरैः वद्भिर्विजयैषिभिः अहं तु रावणं युद्धे ससैन्यं च पुरःसरं सकपुत्रं वदिष्यामि सहोदरयुतं यति ब्राह्ममैन्द्रं च रौद्रं च वायव्यं वारुणं तथा यदि जग्रदोस्त्राणि दुर्निरीक्ष्यानि संयुगे धान्यकं व्यदमिष्यामि निगनिष्यामि राक्षसान् भवताम् अनुज्ञातो विक्रमो मे रुणत्तितं मया तुला विसृष्टा हि शैलवृष्टिनिरन्तरा देवानपि रणे हन्यात् किं पुनस्तानि शाचरान् साकरोऽपि अधियाद्वेला मन्त्र प्रचलेदपि न जाम्बवन्तं समरे कम्बयेत् अरिवागिनी सर्वराक्षससङ्कानां राक्षसाये च पूर्वकाः अलमेको विनाशाय वीरो वालिषूतकभिः पनशस्य ऊरुवेगेन नीलस्य च महात्मनः मन्त्रोऽपि विशीर्येत किं पुनर्युति राक्षसाः सदेवासूरयक्षेषु गन्धर्वो उरगभक्षिषु मैन्दस्य प्रतियोद्धारं संस्तद द्विविधस्य वा अस्मि पुत्रौ महाभागावेतौ प्लवकषत्तमौ एतयो प्रतियोद्धारं न पश्यामि रणाजिरे पितामहवरोत्सोयिकात् परमं दर्भमास्थितौ अमृतप्राशिनावेतौ सर्वबाणात्रशत्तमौ अश्विनोर्मननार्थं ये सर्वलोकपितामहः सर्ववद्यद्वमधुलम् अन्योर्तद्भवान् पुरा वरोत्सेहेन मद्दौ च प्रमद्य महतीं च मुं शूराणाममृतं वीरो भीदवन्तौ प्लवङ्कभौ एदा वेबहि संकृतौ सवाजी रथकुञ्जरां लङ्कां नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः मयैव निगता लङ्का दग्धा भस्मीकृता पुनः राजमार्गेषु सर्वत्र नाम विश्रावितं मया जयति अधिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाभिबालितः जयति अधिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाभिबालितः जयति अधिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाभिबालितः।